धृतिश्री अद्य गोत्रस्य भारद्वाज गोत्रोत्पन्नम। आप लोग बोल भाई अस्मित पिता शिव शंकर जी पीतरस्य वसु स्वरूपाणां विश्वैदेवः नादिमुखां पाद्यम् अनामयं च धृतिश्री धृतिश्री धृतिश्रीः। अद्य अमुक गोत्रस्य भारद्वाज गोत्रोत्पन्नं महात्वस्मित ज्येष्ठ भ्रात पत्नी ताचायं स्वर्गीय कमलेश्वरी देवी नामनी तत्र दाचायं स्वर्गीय तारा देवी नामनी गायत्री स्वरूपिणी विश्वैदेवा नाद्यमुखं पाद्यम् अनामयं च धृतिश्री धृतिश्री। अद्य गोत्रस्य भारद्वाज गोत्रोत्पन्नं मिश्रा जात्योद्भवः अस्मिन् बोलो सपीतरस्य विश्वैदेवा नाद्यमुखां पाद्यम् अनामयं च धृतिश्री धृतिश्री धृतिश्रीः। पूजन कीजिएगा। ओम नमो वाह पितरो रसाय नमो वा पितरो जीवाय नमो वा पितरो।